हें स्त्रिदिवनिरय भूगोचरान् नित्यभद्रान् तामिश्रान्धादिकाख्ये तमसि सुभौलं दुःखयस्यन्यथाज्ञां विष्णोराज्ञाविरिक्तं श्रुतिशतमितिहासादि चाकर्णयामः। वन्देऽहं तं हनुमानिति महितमहापौरुषो बाहुशाली ख्यातस्तेऽग्र्योऽवतारः सहितैहभौ ब्रह्मचर्यादिधर्मैः सस्नेहानां सहस्वान् अहरहरहितं निर्दहं देहभाजाम् औहो माहापहो यः स्पृहयति महतीं भक्तिमद्यापि रामे प्राक्पञ्चाशत्सहस्रैः व्यवहितममितं योजनैः पर्वतं त्वं यावत् सञ्जीवनाद्यौषधनिधिमदितप्राणलङ्कामनैषीः अद्राक्षीदुत्पदं तं ततौ तगिरिमुत्पाटयन्तं गृहीत्वा यान्थं खे राघवाङ्घ्रौ प्रणतमपि तदैकक्षणे त्वां हि लोकः क्षिप्तपश्चात् सलीलं शतमतुलमते योजनानां स उच्चः तावद्विस्तारवांश्चाप्युपुललवैव व्यग्रबुद्ध्या त्वयातः स्वस्वस्थानस्थितातिस्थिरशकलशिलाजालसंश्लेषनष्ट छेदाङ्कः प्रागिवाभूत् कपिवरोपुषस्ते नमः कौशलाय दृष्ट्वा दुष्टाधिपोरः स्फुटितकनकच्चद्वर्म दृष्टास्तिकूटं निष्पिष्टं हाटकाद्रिप्रकटतटतटाकातिशङ्खोऽझनूभूत् एनाजौ रावणारिप्रियनटनपटुर्मुष्टिरष्टं प्रदेष्टुं किं नेष्टे मे सतेष्टा पदकटकदटिकोटिभामृष्टकाष्ठः देव्यादेशप्रणीतिद्रुहिणहरवरावध्यरक्षो विघाताद्यात्सेवोद्यद्दयार्द्रः सह भुजमकरोद्रामनामा मुकुन्दः दुष्प्रापे पारमेष्ट्ये करतलमतुलं मूर्धि विन्यस्य धन्यं तन्वन्भूय प्रभूतप्रणयविकसिताभ्यक्षणस्त्वेक्षमाणः जग्ने निघ्नेन विघ्नो बहुलबलबकध्वंसनाद्येन शोचद्विप्रानुक्रोशपाशैः असविधृतः सुखस्यैकचक्राजनानां तस्मै ते देव कुर्मः गुरुकुलपतये कर्मणा च प्रणामान् किर्मीरं दुर्मतीनां प्रथममथः च यो नर्मणा निर्ममाथ निर्मग्नन्नत्ययत्नं विजरवरजरासन्धकायास्थिसन्धीन् युद्धे त्वं सध्वरे वा पशुमिव दमयन् विष्णुपक्षद्विरीशं यावत् प्रत्यक्षभूतं निखिलमखभुजं तर्पयामासिथासौ तावत्यायोजितृप्त्या किमु वद भगवन् राजसूयाश्वमेधे श्वेलाक्षीनाटहासं तवरणमरिहन् उद्गतोद्दामबाहोः बह्वक्षौहिण्यनीकक्षपणसुनिपुणं यस्य सर्वोत्तमस्य शुश्रूषार्थं च कर्ता स्वयमयमथ स्वं वक्तुमानन्दतीर्थः श्रीमन्नामन् समर्थः त्वमपि हि युवयोः पादपद्मं प्रपद्ये दृश्यन्तीं हृद्रुहं मां द्रुतमनिलबलाद्रावयन्तीमविद्यानिद्रां विद्राव्य सद्यो रचनपटुमथापाद्य विद्यासमुद्र वाग्देवीं सासु विद्या